राम राम राम। नमः सर्वेभ्यः। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजोवारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। We have completed the first four stutis. We will be moving on to the fifth stuti today. That is the final stuti of our course, Gajendra Stuti. Gajendra Uvacha. गजेन्द्र उवाच गजेन्द्र उवाच ॐ नमो ॐ नमो भगवते तस्मै भगवते तस्मै यत एतत् यत एतत् चिदात्मकम् चिदात्मकम् पुरुषाय आदिबीजाय आदिबीजाय परेशाय अभिधीमहि अभिधीमहि गजेन्द्र उवाच गजेन्द्र उवाच ॐ नमो भगवते तस्मै ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् यत एतच्चिदात्मकम् पुरुषायादिबीजाय पुरुषायादिबीजाय परेशायाभिधीमहि ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि पुरुषायादिबीजाय परेशायाभिधीमहि गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि Continue. यस्मिन्निदम् यतश्चेदम् येनेदम् य इदं स्वयम्
य इदं स्वयं य इदं स्वयं योऽस्मात् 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 परस्माच्च परः परस्माच्च परः परस्माच्च परः तं प्रपद्ये तं प्रपद्ये तं प्रपद्ये स्वयंभुवम् स्वयंभुवं स्वयंभुवम् यस्मिन्निदं यतश्चेदम् यस्मिन्निदं यतश्चेदं यस्मिन्निदं यतश्चेदं ये यस्मिन् tell once more. यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयम् येनेदं य इदं स्वयं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परः योऽस्मात् परस्माच्च परः योऽस्मात् परस्माच्च परः तं प्रपद्ये स्वयंभुवम् तं प्रपद्ये स्वयंभुवम् तं प्रपद्ये स्वयंभुवम् यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परः तं प्रपद्ये स्वयंभुवम् तं प्रपद्ये only makara मकारम् ओके I was saying nakara sorry pakara pavarga so makara only तं प्रपद्ये स्वयंभुवम् good यस्वात्मनि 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 इदम् इदं इदं निजमायया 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 अर्पितम् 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 क्वचिद्विभातम् क्वचित् विभातम् क्वचित् विभातम् क्वच तत् क्वच तत् क्वच तत् तिरोहितम् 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 अविद्धदृक् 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 साक्ष्युभयम् साक्षुभयम् साक्ष्युभयम् तदीक्षते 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 स आत्ममूलः स आत्ममूलः स आत्ममूलः अवतु माम् अवतु माम् अवतु माम् परात्परः परात् परः परात् परः यस्वात्मनीदम् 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 निजमाययार्पितम् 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 क्वचिद्विभातम् क्वचित् विभातम् क्वचित् विभातम् क्वच तत्तिरोहितम् क्वच तत्तिरोहितम् क्वच तत्तिरोहितम् अविद्धदृक्साक्षी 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 उभयन्तदीक्षते उभयन्तदीक्षते
उभयं तदीक्षते स आत्ममूलोऽवतु स आत्ममूलोऽवतु स आत्ममूलोऽवतु मां परात्परः मां परात् परः मां परात् परः यस्वात्मनीदन्निजमाययार्पितम् यस्वात्मनीदन्निजमाययार्पितं यस्वात्मनीदन्निजमाययार्पितम् क्वचिद्विभातं क्व च तत्तिरोहितम् क्वचित् विभातं क्व च तत्तिरोहितं क्वचित् विभातं क्व च तत्तिरोहितम् अविद्धदृक्साक्ष्युभयं तदीक्षते अविद्धदृक्साक्ष्युभयं तदीक्षते अविद्धदृक्साक्ष्युभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः स आत्ममूलोऽवतु मां परात् परः स आत्ममूलोऽवतु मां परात् परः यस्वात्मनीदन्निजमाययार्पितं क्वचित् विभातं क्व च तत्तिरोहितम् अविद्धदृक्साक्ष्युभयं तदीक्षते स आत्ममूलोऽवतु मां परात् परः नेक्स्ट कंटिन्यू कालेन पञ्चत्वम् कालेन पञ्चत्वं कालेन पञ्चत्वम् इतेषु कृत्स्नशः इतेषु कृत्स्नशः इतेषु कृत्स्नशः लोकेषु पालेषु लोकेषु पालेषु लोकेषु पालेषु च सर्वहेतुषु च सर्वहेतुषु च सर्वहेतुषु तमस्तदासीत् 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 गहनं गभीरम् गहनं गभीरं गहनं गभीरम् यस्तस्य पारे यस्तस्य पारे यस्तस्य पारे अभिविराजते विभुः अभिविराजते विभुः अभिविराजते विभुः कालेन पञ्चत्वम् कालेन पञ्चत्वं कालेन पञ्चत्वम् इतेषु कृत्स्नशः इतेषु कृत्स्नशः इतेषु कृत्स्नशः कालेन पञ्चत्वमितेषु कृत्स्नशः कालेन पञ्चत्वमितेषु कृत्स्नशः कालेन पञ्चत्वमितेषु कृत्स्नशः लोकेषु पालेषु च लोकेषु पालेषु च लोकेषु पालेषु च सर्वहेतुषु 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 लोकेषु पालेषु च सर्वहेतुषु लोकेषु पालेषु च सर्वहेतुषु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् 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 गहनं गभीरम् गहनं गभीरं
गहनं गभीरम् तमस्तदासीद् गहनं गभीरम् तमस्तदासीत् गहनं गभीरम् तमस्तदासीत् गहनं गभीरम् यस्तस्य पारे यस्तस्य पारे यस्तस्य पारे अभिविराजते विभुः अभिविराजते विभुः अभिविराजते विभुः यस्तस्य पारेऽभिविराजते विभुः यस्तस्य पारेऽभिविराजते विभुः यस्तस्य पारेऽभिविराजते विभुः कालेन पञ्चत्वमितेषु कृत्स्नशः लोकेषु पालेषु च सर्वहेतुषु तस्मात् तदासीत् तमस्तदासीत् तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवाः न यस्य देवाः न यस्य देवाः ऋषयः ऋषयः पदं विदुः पदं विदुः जन्तुः पुनः जन्तुः पुनः कोर्हति कोर्हति गन्तुमीरितुम् गन्तुमीरितुम् यथा नटस्य यथा नटस्य आकृतिभिः आकृतिभिः विचेष्टतः विचेष्टतः दुरत्यय दूरत्यय अनुक्रमणः अनुक्रमणः समावतु समावतु न यस्य देवाः न यस्य देवाः ऋषयः पदं विदुः ऋषयः पदं विदुः न यस्य देवा ऋषयः पदं विदुः न यस्य देवा ऋषयः पदं विदुः न यस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोर्हति जन्तुः पुनः कोर्हति गन्तुमीरितुम् गन्तुमीरितुम् यथा नटस्य आकृतिभिर्विचेष्टतः आकृतिभिर्विचेष्टतः दुरत्ययानुक्रमणः दूरत्ययानुक्रमणः समावतु न यस्य देवा ऋषयः पदं विदुः न यस्य देवा ऋषयः पदं विदुः न यस्य देवा ऋषयः पदं विदुः जन्तुः पुनः
कोऽर्हति गन्तुमीरितुम् जन्तुः पुनः कोऽर्हति गन्तुमीरितुं जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतः यथा नटस्याकृतिभिर्विचेष्टतः यथा नटस्याकृतिभिर्विचेष्टतः दुरत्ययानुक्रमणः समावतु दूरत्ययानुक्रमणः समावतु दूरत्ययानुक्रमणः समावतु न यस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतः दुरत्ययानुक्रमणः समावतु दिदृक्षवः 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 यस्य पदम् यस्य पदं सुमङ्गलम् सुमङ्गलं विमुक्तसङ्गाः विमुक्तसङ्गाः मुनयः मुनयः सुसाधवः सुसाधवः चरन्ति चरन्ति अलोकव्रतम् आलोकव्रतम् अव्रणं वने अव्रणौ वने भूतात्मभूताः भूतात्मभूताः सुहृदः सुहृदः समे गतिः समे गतिः दिदृक्षवो यस्य दिदृक्षवो यस्य पदं सुमङ्गलम् पदं सुमङ्गलम् विमुक्तसङ्गाः विमुक्तसङ्गाः मुनयः सुसाधवः मुनयः सुसाधवः चरन्त्यलोकव्रतम् चरन्त्यलोकव्रतम् अव्रणौ वने भूतात्मभूताः भूतात्मभूताः सुहृदः समे गतिः सुहृदः समे गतिः दिदृक्षवो यस्य पदं सुमङ्गलम् दिदृक्षवो यस्य पदं सुमङ्गलम् विमुक्तसङ्गा मुनयः सुसाधवः विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणौ वने चरन्त्यलोकव्रतमव्रणौ वने
वने चरन्त्यलोकव्रतमव्रणौ वने भूतात्मभूताः सुहृदः समे गतिः भूतात्मभूताः सुहृदः समे गतिः भूतात्मभूताः सुहृदः समे गतिः दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणौ वने भूतात्मभूताः सुहृदः समे गतिः. We will revise all the 6 shlokas of today and then we will move on to contemplation. Ramya, you can recite these 6. गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परः तं प्रपद्ये स्वयंभुवम् यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्व च तत्तिरोहितम् अविद्धदृक्साक्ष्युभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नशः लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतः दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणौ वने भूतात्मभूताः सुहृदः समे गतिः. Good.